नमो नमः। ईपीजी पाठशालायां भवतां समेषामपि हार्दं स्वागतम्। अहं बिहारीलाल शर्मा, दिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य ज्योतिष विभागे सह आचार्योऽस्मि। अद्य वयं ज्योतिषशास्त्रस्य उद्भवो विकासश्च इति विषयमधिकृत्य अध्ययनं करिष्यामः। अस्य पाठ्यांशस्य तत्र तत्त्वानि वर्तन्ते। ज्योतिषशास्त्रस्य सामान्य परिचयः, ज्योतिषशास्त्रस्य प्रवर्तकाचार्याणां परिचयः, ज्योतिषशास्त्रस्य व्यावहारिकी उपयोगिता, अथ च ज्योतिषशास्त्रस्य स्कन्धत्रयं विशिष्ट ज्योतिर्विदां परिचयश्च। वेदस्य षट्सु अङ्गेषु अन्यतमम् अङ्गं ज्योतिषशास्त्रम् अस्ति। तेन शास्त्रमिदं चक्षुष्त्वेन स्मर्यते वेदपुरुषस्य। यथा कोऽपि जनाः चक्षुषाङ्गेन हीनः किमपि कर्तुं न प्रभवति, तथैव शास्त्रस्य ज्ञानं विना व्यवहारे कोऽपि जनाः किमपि कर्तुं समर्थो न भवति। अनेनैव कारणेन आचार्येण भास्कराचार्येण तत्र प्रतिपादितमस्ति सिद्धान्तशिरोमणौ वेदचक्षुः किलेदं स्मृतं ज्योतिषं मुख्यता चाङ्गमध्ये यस्य तेनोच्यते संयुतोऽपि इतरैः कर्णनाशादिभिः चक्षुषाङ्गेन हीनो न किञ्चित् करः। वस्तुतः असीमिते अस्मिन् नभोमण्डले यानि तेजोमयानि बिम्बानि दृश्यन्ते तानि सर्वाणि समष्ट्या ज्योतिष्पदेन व्यवह्रियन्ते। तेषु ज्योतिर्बिम्बेषु यानि सदैकरूपगतिकानि सन्ति तानि नक्षत्रशब्देन व्यवह्रियन्ते। यानि च प्रतिदिनं भिन्न भिन्न गतिकानि सन्ति तानि ग्रहशब्देन उच्यन्ते। तेन यस्मिन् शास्त्रे ज्योतिर्पिण्डानां ग्रह नक्षत्र तारकादीनां स्थिति गति प्रभावादि वर्णनं यस्मिन् शास्त्रे क्रियते तदेव शास्त्रं ज्योतिषशास्त्रम्। तत्र हि ज्योतिषां ग्रह नक्षत्राणां गतिं स्थितिं चाधिकृत्य कृतं शास्त्रं ज्योतिषशास्त्रम् इति। अस्यां हि परिभाषायां मध्यकाले किञ्चित् परिवर्तनं सञ्जातम्। तेन ज्योतिषां ग्रह नक्षत्राणां बोधकं शास्त्रं ज्योतिषशास्त्रम् इति। अत्र अस्यां हि परिभाषायां बोधक शब्दाः व्यापकत्वेन अङ्गीक्रियते। तेन यत्र यस्मिन् वा शास्त्रे ग्रह नक्षत्राणां गतयः स्थितयः परिभ्रमण नियमः चंद्रशृंगोन्नति ज्ञानं याम्योत्र लंघन काल ज्ञानं दिगदेश काल ज्ञानं ग्रहण ज्ञानं भौतिकेषु च पदार्थेषु ग्रहाणां प्रभावस्य परिज्ञानं भवति तच्छास्त्रं ज्योतिषशास्त्रम् इति कथ्यते। इदं हि शास्त्रं स्कन्धत्रयेषु विभक्तम् अस्ति। सिद्धांत संहिता होरा भेदत्वात् शास्त्रमिदं सर्वेषु शास्त्रेषु व्यावहारिक उपयोगत्वात् मूर्धन्यत्वं भजति। अनेनैव तत्रोक्तम् अस्ति यथा शिखा मयूराणां नागानां मणयो यथा तद्वद् वेदांगशास्त्राणां ज्योतिषं मूर्धनि संस्थितम्। नारदेनपि तत्र प्रतिपादितमस्ति विनयितदखिलं श्रौत स्मार्तकरं न सिद्ध्यति तस्मात् जगत हिताय इदं ब्रह्मणा रचितं पुरा। वेद चक्षु किलेदं स्मृतम् इदं हि शास्त्रं वेद चक्षु वेद पुरुषस्य चक्षुस्त्वेन व्यवह्रियते।
वेदस्य अर्थावबोधाय शास्त्रमिदं महत्वपूर्णां भूमिकां निर्वहति। ज्योतिष शब्दस्य व्याख्या नैकरूपेण लभ्यते। ज्योतिषीम् अस्य सन्ति विवेचनीयत्वेनेति ज्योतिषम्। अत्र ज्योतिष शब्दान् मत्वर्थीयः अच् प्रत्ययो जातः। तदधीते तद्वेदवा ज्योतिषिकः इति शब्दः ठक् प्रत्यये सति सिद्धो भवति। तदधिकृत्य कृतो ग्रन्थो ज्योतिषः सूर्यसिद्धान्तादिरित्यपि विवक्तुं शक्यते। केचित् विद्वांसः ज्योतिंसि अधिकृत्य कृतो ग्रन्थः इति व्युत्पत्तिम् आश्रित्य शास्त्रमपि ज्योतिष्पदेन व्यवहरन्ति। केचित् विद्वांसः ज्योतिर्विद्यारूपे अर्थे ज्योतिष शब्दः रूढः अस्ति इति कथयन्ति। विविध रूपेण विवेचने सति वस्तुतः शास्त्रमिदं ज्योतिष्पदेन व्यवह्रियते। यतो हि लब्धमुनिमारभ्य कमलाकर भट्ट पर्यन्तं ये ज्योतिर्विषय ग्रंथ प्रणेतारः सन्ति ते सर्वत्र ज्योतिषम् इत्येव पदं व्यवहृतवन्तः सन्ति। ज्योतिष शास्त्रस्य महत्त्वं। ज्योतिषं व्यवहार शास्त्र रूपेण अवमन्यते। शास्त्रस्यास्य उपयोगः व्यवहारे प्रामुख्येन क्रियते। शास्त्रमिदं जनान् प्रत्यक्षमेव उपकरोति। यथा ग्रहाणां काल अवस्था गत्यादि निर्देशनं, कर्म संपादनाय मुहूर्तादि कथनं, शुभाशुभ फल कथनं चेति। शास्त्रस्यास्य महन् महत्त्वं दृष्ट्वैव नारद संहितायां प्रोक्तमस्ति। विनै तदखिलं श्रौत स्मार्त कर्म न सिद्ध तस्मात् जगत हितायदं ब्रह्मणा रचितं पुरा। मुहूर्त ज्ञानम दिग्ज्ञानम तिथिवारादि ज्ञानम च अस्मात् शास्त्रादेव संभवन्ति। अनेन विना व्यवहारो नैव सिद्ध्यति। अतो अस्योपयोगित्वम् अपरिहार्यमस्ति व्यवहारे। अस्माभिः क्षणे क्षणे पदे पदे च शास्त्रस्यास्य महन् महत्त्वम् अनुभूयते स्वीक्रियते च। अतएव उक्तमस्ति प्रत्यक्षं ज्योतिषं शास्त्रं चन्द्रार्कौ यत्र साक्षिणौ। अप्रत्यक्षाणि शास्त्राणि विवादस्तेषु केवलम्। शास्त्रमिदं वेदांगम। तर्हि वेदांगत्वेन वेदांग ज्योतिषस्य द्विधा विवेचनं क्रियते। वेदांगरूपेण ज्योतिषं वेदांगेषु ज्योतिषं च। वेदांगानां संख्या 6 वर्तते। शिक्षा, कल्पो, व्याकरणं, निरुक्तं, छन्दो, ज्योतिषं च। वेदानाम् अर्थावबोधः सम्यक्तया येन भवति तदेव वेदांगमुच्यते। वेदांगानां ज्ञानं विना वेदार्थः सम्यक् रूपेण नैव ज्ञातुं शक्यते। वेदांग रूपेण यत् ज्योतिषम् अस्ति तस्य लब्धमुनिना विरचितः वेदांग ज्योतिषम् इति मुख्य ग्रंथो अस्ति। वेदेभ्यः समुद्भूतम् इदं ज्योतिष शास्त्रं लोक व्यवहारे स्वतंत्र रूपेण उपयुज्यते। ग्रहाणां कालावस्था गत्यादि निर्देशेन, कर्म संपादन निमित्तक मुहूर्तादि कथने शास्त्रेण अनेन प्रतिपादिताः सिद्धान्ताः वैशिष्ट्यपूर्णां मौलिकतां वहन्ति। अत इदं ज्योतिष शास्त्रं शास्त्रान्तरोपकारकं जगद व्यवहार प्रवर्तकं च अस्ति। ज्योतिष शास्त्रस्य प्रवर्तकाचार्याः तत्सम्बद्ध ग्रन्थाश्च। कश्यप संहितानुसारेण ज्योतिष शास्त्र प्रवर्तकाः 18 संख्याकाः आचार्याः ते च यथा: सूर्यपितामहो व्यासो, वसिष्ठोऽत्रि पराशरः, कश्यपो नारदो गर्गो, मरीचि मनुरंगिरा, लोमसः पौलिशश्चैव, च्यवनो यवनो भृगुः, शौनको अष्टादशाश्चैते ज्योतिः शास्त्र प्रवर्तकाः। ज्योतिष शास्त्रं सिद्धांत संहिता होरा भेदेन स्कंधत्रये विभक्तमस्ति। मतमिदं नारद संहितायाम् इत्थं प्रतिपादितम् अस्ति: सिद्धांत संहिता होरा रूप स्कंधत्रयात्मकं, वेदस्य निर्मलं चक्षुः ज्योतिष शास्त्रम् अकल्मषम्। तत्र आद्यः सिद्धांत प्रभागो गणित शब्देनपि अभिधीयते। स्कंधोऽयं ग्रह गणित, पाटी गणित, बीज गणित भेदेन त्रिविधः: ब्रह्मा, वसिष्ठः, सोमः, सूर्यश्चित्यस्य प्रवर्तकाः आचार्याः। अनन्तरम् अस्मिन् प्रभागे आर्यभट्ट, ब्रह्मगुप्त, बराहमिहिर, भास्कराचार्य, कमलाकर प्रभृतयः
आचार्याः संजाताः ये स्वविशिष्ट ग्रंथ माध्यमेन ज्योतिष शास्त्रे महद योगदानं प्रदत्तवन्तः। सूर्य सिद्धान्तः आर्ष ग्रंथो अस्ति। ततश्चार्यभट्टस्य आर्यभट्टीयं, ब्रह्मगुप्तस्य ब्राह्मस्फुट सिद्धान्तः, वराहमिहिरस्य पंच सिद्धांतिका, भास्कराचार्यस्य सिद्धांत शिरोमणिः, कमलाकरस्य सिद्धांत तत्व विवेकश्च अस्य स्कन्धस्य मान्याः विशिष्टाश्च ग्रन्थाः सन्ति। स्कन्धेऽस्मिन् सिद्धान्तकरण व्यक्ताव्यक्त चापज्या क्षेत्र गणित विषयकाः ग्रन्थाः आगच्छन्ति। ज्योतिषस्य द्वितीयः संहिता स्कन्धः मुहूर्तादिकालचक्रस्य वर्णनं करोति। संहिता स्कन्धे कृत्स्नेन सामूहिक रूपेण फल विवेचनं भवति। आर्ष ग्रंथ रूपेण बृहस्पति काश्यप नारद संहिता स्मृयन्ते। प्रभागेऽस्मिन् आचार्य ब्राह्ममिहिर कृता बृहत् संहिता प्रामाणिक ग्रंथ रूपेण सम्प्रति अभिमन्यते। स्कन्धेऽस्मिन् स्थल गगन जात विविध प्राकृतिक लक्षण फलादेश विषयकाः ग्रन्थाः आगच्छन्ति। ज्योतिषस्य तृतीयो होरास्कन्धः फलित ज्योतिष नाम्ना विधीयते। होरास्कन्धः जातक ताजिक भेदेन द्विधा विभक्तो अस्ति। अस्मिन् स्कन्धे विविध जातक ताजिक प्रश्न मुहूर्त विषयकाः ग्रन्थाः आगच्छन्ति। ब्राह्ममिहिरस्य बृहज्जातकं, नीलकण्ठस्य ताजिक नीलकण्ठी च प्रभागेऽस्मिन् प्रामाणिकौ ग्रन्थौ स्तः। ज्योतिषशास्त्रस्य विकासः। ज्योतिषशास्त्रमपि शास्त्रान्तरवत् नैकाः अवस्थाः संक्रम्य अधुनातनीम् अवस्थां प्राप्तुं दृश्यते। जिज्ञासैव ज्ञानस्य आविष्कारिणी। ग्रह नक्षत्र विषयक जिज्ञासैव ज्योतिषशास्त्रस्य आविर्भावे हेतुरस्ति। प्राक्तनकाले मानवः सूर्यचन्द्रग्रह नक्षत्र तारकान् दृष्ट्वा तेषां वैशिष्ट्यं सम्यक् रूपेण नैव जानाति स्म, किन्तु प्रकृतौ तेषां स्थितिम् अवलोक्य कदाचित् चिन्तनम् अवश्यमेव करोति स्म। तदेव चिन्तनं शनैः शनैः समृद्धिं प्राप्य प्रस्फुटितं जातम्। अनन्तरं नवीनानुभव संयोजन पूर्वकं लौकिक ग्रन्थेषु स्फुटत्वम् अगमत्। अनेन कारणेन ज्योतिषशास्त्रस्य विकासः पञ्चसु अवस्थासु विभज्यते। प्राग्वैदिक कालः, वैदिक संहिता कालः, वेदांग कालः, सिद्धांत कालः, आधुनिक कालश्चेति। प्राग्वैदिक कालो वेद मंत्र संग्रहादपि प्राचीनतरः कालः अस्ति। कालेऽस्मिन् ज्योतिष विषये स्वल्पमेव ज्ञानम् आसीत्। अस्य यथा यथं विकसितं रूपं वेद मंत्रेषु दृश्यते। यथा नाभ्यासीदन्तरिक्षग्वंशिष्णोऽध्यौः समवर्तत, पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्। ऋग्वेद संहितायां चंद्रमा मनसो जातश्चक्षोः सूर्यो अजायत, श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। द्यौरन्तरिक्षे प्रतिष्ठान्तरिक्षं पृथिव्याम् ऐतरेय ब्राह्मणेऽपि एतदुक्तमस्ति। संवत्सर मास ऋतुपक्ष अहोरात्र सूर्य चंद्रादि विषये तत्तत् स्थलेषु विशिष्टं वर्णनम् अस्ति। षड्रात्रिर्दीक्षितः स्यात्, षड्वा ऋतवः संवत्सरः। 12 रात्रिर्दीक्षितः स्यात्, 12 मासाः संवत्सरः। 13 रात्रिर्दीक्षितः स्यात्, 13 मासाः संवत्सरः। तैत्तिरीय संहितायाम् इत्थं वेदानां संहिता भागे ब्राह्मण भागेषु बहुविधा हि ज्योतिष विषयाः प्रसंगानुसारेण प्रतिपादिताः सन्ति। वेदाः मुख्यरूपेण ज्योतिषमेव अवलम्ब्य नैव प्रवृत्ताः। तेषु हि सर्वविषयकं ज्ञानं समृद्धमस्ति। वेदेषु एतादृशः कश्चन प्रसंगः नास्ति यत्र ज्योतिषशास्त्रमेव अधिकृत्य विशिष्टं विवेचनं प्राप्य, किन्तु प्रसंगवशात् अनेकेषु स्थलेषु ज्योतिष विषयाः आगताः सन्ति। अनेन ज्ञातुं शक्यते यत् प्राक्तनकाले ज्योतिषशास्त्रं लौकिक शास्त्ररूपेण प्रथितम् आसीत्। वैदिक संहितासु ज्योतिषस्य यादृशं स्वरूपम् उपलभ्यते तेन अनुमातुं शक्यते यत् ततोपि पूर्वं
ज्योतिषस्य स्वरूपं निश्चितम् आसीत्। ज्योतिषस्य व्यवहारः लोके निश्चितरूपेण आसीत्। ज्योतिषशास्त्रस्य वैदिककालः ऋग्वेदादारभ्य लग्धमुनिकालपर्यन्तं चलति। तदनन्तरं ज्योतिषशास्त्रस्य वेदाङ्गकालः प्रचलति। कालेऽस्मिन् ज्योतिषशास्त्रस्य वेदाङ्गत्वेन विवेचनं क्रियते। वेदाङ्गरूपेण यत् ज्योतिषं प्रवर्तते स्म तस्य लग्धमुनिप्रणीतं वेदाङ्गज्योतिषमिति ग्रन्थः वसिष्ठादि ऋषिभिः प्रोक्ता संहिताश्च प्रतिपोषणं कुर्वन्ति। ततश्च सिद्धान्तकाले ज्योतिषीय सिद्धान्तानां स्थिरीकरणं ज्योतिषस्य स्कन्धत्रय विभाजनं च कृतम्। कालोऽयम् आर्यभट्टस्य आर्यभट्टी ग्रन्थम् आरभ्य कमलाकरस्य सिद्धान्त तत्व विवेक ग्रंथ पर्यन्तं प्रचलति। तदनन्तरं ज्योतिषशास्त्रस्य आधुनिक कालः समुदेति। कालेऽस्मिन् नैके विद्वांसो विशिष्ट ग्रन्थानां निर्माणं कृतवन्तः, यथा नीलाम्बरस्य चापीय त्रिकोणगणितं, बापुदेवस्य सरलत्रिकोणमिति, सुधाकरस्य गणकतरङ्गिणी प्रभृति ग्रन्थाः, शङ्करबालकृष्णस्य ज्योतिषशास्त्रस्य इतिहासश्चेति। अस्य दिग्दर्शनं छायाचित्रेण अत्र क्रियते। ज्योतिषस्य सिद्धान्तस्कन्धः। वैदिक साहित्ये वेदांग ज्योतिषे च यत् ज्योतिष विषयकं विवरणं प्राप्यते तत् ग्रहाणां स्पष्ट गतिस्थिति बोधनाय पर्याप्तं नासीत्। अतएव सिद्धांत ग्रन्थानां विनिर्माणं प्रारभत। आचार्य ब्राह्ममिहिरेण स्वरचित पंच सिद्धांतिकायां निरूपिताः पौलिस रोमक वासिष्ठ सौर पैतामह सिद्धांताः विविध सिद्धांतेषु प्रमुखाः आसन्। वस्तुतः एतत् प्राचीन सिद्धांत पंचकम् आसीत्। तत्र सौर सिद्धांत एव अनुभव विषयः, पौलिस कृताः दृक् प्रतीति विषयः, रोमकः ततो प्राचीन एव, पैतामह वासिष्ठौ तु नितान्त प्राचीनौ, यदनुसारं दृग्गणितैक्यता कथमपि न भवितुं शक्यते। अतः सिद्धांत ग्रंथेषु आर्षरूपेण विख्यातं सूर्य सिद्धांत ग्रंथमेव प्रामुख्येन वयं जानीमः। सम्प्रति यो ग्रन्थः एतन्नाम्ना प्रसिद्धः अस्ति तस्य वर्णनं तत् प्रायोगिक विवरण पुरस्सरम् अग्रे क्रियमाणमस्ति। सूर्य सिद्धान्तः। पंच सिद्धांतिका ग्रंथे सूर्य सिद्धान्तः स्पष्टतर सिद्धांत रूपेण गृहीतः। नैकेषु सिद्धांत ग्रंथेषु एतत् प्रतिपादितम् अस्ति। यदयं सूर्य सिद्धान्तः त्रिविधः स्मर्यते यत्र तत्र। प्रथमः सूर्य सिद्धान्तः आर्ष पैतामह वसिष्ठ समकालिकः अस्ति। द्वितीयः ब्राह्ममिहिरेण पंच सिद्धांतिका ग्रंथे विशिष्टतया विवर्णितः। तृतीयश्च सूर्य सिद्धांत नामके ग्रंथे विवर्णितः अस्ति। सूर्य सिद्धांतो न केवलं चंद्र सूर्ययोरेव गतिस्थिति निरूपणं करोति, अपितु गगनमण्डले स्थितानां समेषां ग्रहाणां गत्यादि निरूपणं करोति। अस्य सिद्धान्तस्य दृक् प्रतीति विषयता एव अस्य प्रसिद्धौ हेतुरस्ति। अत्र पंच सिद्धांतिका ग्रन्थमनुसृत्य सिद्धान्तस्यास्य केचन पक्षाः समुपस्थाप्यन्ते, यथा अधिमासानयनं, वर्षायुते घृतिघने नववसु गुणरसरसाः स्युरधिमासाः, सवित्रे शरनव खेन्द्रियार्णवा शान्ति विप्रलयाः। पंच सिद्धांतिकायां प्रथमाध्याय 14 श्लोकाः। सूर्य सिद्धांतानुसारेण पंचषष्ट्यधिक शतत्रयं दिनानि 15 घट्याः 31 फलानि 30 विपलानि एतन्मितं वर्षमानमस्ति। मध्यरात्रितो युगारम्भश्च भवति। आधुनिकः सूर्य सिद्धान्तः प्रायः आर्यभट्टम् अनुसरति। प्रस्तुते अस्मिन् सिद्धान्ते 14 संख्याकाः अधिकाराः सन्ति। तत्र मध्यम स्पष्ट दिगदेशकाल छेद्यक चंद्रग्रहण सूर्यग्रहण ग्रहयुति भग्रहयुति उदयास्त चंद्रशृंगोन्नति पात भूगोल ज्योतिषोपनिषद मान संज्ञका इति आर्षः सूर्य सिद्धांत ग्रंथः स्यात् प्राचीनः सूर्य सिद्धांतो वा स्यात् तस्य सिद्धांत ज्योतिषस्य प्रसिद्ध ग्रंथेषु महत् प्रभावः जातो अस्ति। सूर्य सिद्धांत ग्रंथस्य परमोपयोगित्वं दृष्ट्वैव नैकैः परकालिकैः विद्वद्भिः
एतदुपरि विविधाः टीकाग्रन्थाः संग्रथिताः सन्ति। टीकाग्रन्थेषु रङ्गनाथस्य गूढार्थप्रकाशिका, नृसिंहदैवज्ञस्य सौरभाष्यं, विश्वनाथस्य गहनार्थप्रकाशिका चेत्यादयः टीकाः मुख्यतां वहन्ति। सोमसिद्धान्ताः। चन्द्रमसः सौनकाय उपदिष्टाः सिद्धान्ताः सोमसिद्धान्तशब्देन ज्ञायते। ग्रन्थोऽयं 10 अध्यायेषु विभक्तः अस्ति। अत्र 35,103 श्लोकाः सन्ति। ब्रह्मगुप्तः एनं सिद्धान्तं किमपि दूषणं विनैव गृह्णाति। अयमपि सिद्धान्तः अतीव प्राचीनतां वहति। पंचसिद्धान्तिका। ज्योतिषशास्त्रस्य सिद्धान्तप्रभागे ब्राह्मणविरचिताः पंचसिद्धान्तिका ग्रन्थः अतीव विशिष्टतां वहति। पंचसिद्धान्तिका ग्रन्थस्य अपरनाम कश्चन करणग्रन्थोऽप्यस्ति इति बृहत्संहितायाम् उक्तमस्ति। वक्रानुवक्रास्तमयोदयाद्यास्तारा ग्रहाणां करणे मयोक्ताः। पंचसिद्धान्तिकायां प्रथमाध्याये 10मो श्लोकः। ज्योतिषस्य संहितास्कन्धः। ग्रहाणां सामूहिक प्रभावो यस्मिन् स्कन्धे ज्ञायते स एव संहितारूपेण अभिमन्यते। संहिता प्रभागे शुभाशुफलज्ञानस्य विधयः वर्ण्यन्ते। तत्कार्त्स्नयोपनयस्य नाम मुनिभिः संकीर्तते संहिता। इत्थं विवाहादिशुभकर्मणां कृते शुभमुहूर्तविचारः संहिता ग्रन्थेष्वेव क्रियते। अत्र सूर्यादिग्रहाणां चारस्तेन जायमानानां शुभाशुफलानां वर्णनं भवति। समष्टिगत फल विचारः वस्तुतः यत्र क्रियते सोऽयं स्कन्धः संहितास्कन्धः। अस्मिन् स्कन्धे नारद संहिता ग्रन्थः समायाति। नारद संहिता 55 अध्यायेषु विभक्ता अस्ति। जगतः शुभाशुभ निरूपणं, यज्ञाध्ययन संक्रांति षोडश कर्मणां तत्काल विनिर्णयः, संवत्सरादि फल विचारः, कृत्येषु मुहूर्त विचारः, शांति प्रकरणम उल्का विचारश्चात्र निरूपित विषयाः। बृहत् संहिता। बृहत् संहिता वाराही संहिता अप्युच्यते। आचार्यो ब्राह्ममिहिरः अस्य प्रणेता अस्ति। ग्रन्थेऽस्मिन् षडधिकशताध्यायाः सन्ति। तत्र प्रारम्भस्य 11 सूर्यादि नवग्रहाणां चारो विवरणितो अस्ति। नक्षत्रमण्डले एतेषां नवग्रहाणां गमनेन जायमानानां शुभाशुफलानां वर्णनं कृतमस्ति। 12-13 अगस्त्यस्य सप्तर्षीणां च उदयादि वर्णनं कृतमस्ति। 14 नाम कूर्माध्यायो अस्ति। तदन्तर्गते कूर्मचक्रनिर्माणपुरस्सरम् अमुकामुकदेशेषु नक्षत्राणाम् आधिपत्यविषयकं वर्णनं कृतमस्ति। इत्थमेव सम्पूर्णे अपि ग्रन्थे शुभाशुभविवेचनं विस्तृत्य कृतमस्ति। अद्भुतसागरः। अद्भुतोऽयम् अद्भुतसागरः। ग्रन्थोऽयं वङ्गेशेन लक्ष्मणसेनेन प्रारब्धस्तत्तनयेन बल्लालसेनेन 89-10 परिपूरिताः। बृहत्संहितायां यथा हि विविधाः विषयाः प्रतिपादिताः सन्ति तथैव अद्भुतसागरेऽस्मिन्नपि विस्तरेण विविधाः विषयाः विवेचिताः। ज्योतिषस्य होरास्कन्धः। यथास्माभिः प्रागेवोक्तं यत् होरास्कन्धः जातक ताजिक इति भेदेन द्विविधो अस्ति। मानवस्य जन्मकालिकग्रहैः तत्कालिकतिथिनक्षत्रैर्वा तज्जीवने जायमान सुख दुःखादि निर्णयो यस्मिन् शास्त्रे क्रियते तदेव होराशास्त्रं जातकशास्त्रं वा समुच्यते। अस्मिन्नेव स्कन्धे ताजिक नाम्नी नवीन शाखा अनन्तरं निर्गता। सामान्यतो यत्र ग्रहस्थिति तिथि नक्षत्रादि द्वारा मनुष्यस्य सुख दुःखाद्यवाप्तिर्निर्णीयते तदेव होराशास्त्रमुच्यते। होरा शब्दः अहोरात्र शब्दस्य आद्यन्ताक्षर विलोपेन निष्पन्नो अस्ति। यथा अहोरात्रस्य पूर्वान्त्यलोपाद् होरावशिष्यते। पाराशर होराशास्त्रे तदुक्तमस्ति। होराशास्त्रे मनुष्यस्य प्राग्जन्मोपार्जित कर्मणां सदसत्फल कथनं क्रियते। यथा कर्मार्जितं पूर्वभवे सदादि यत्तस्य पंक्तिं समभिव्यनक्ति इति बृहज्जातके प्रतिपादितम् अस्ति। होराशास्त्रं शुभस्य अशुभस्य अवश्यं भाविनो वा फलस्य अभिव्यञ्जनं करोति। ग्रहा हि पूर्वजन्मनि
कृतकर्म भी अर्जितं शुभाशु फलं व्यञ्जयन्ति। यस्य जातकस्य यादृशं संचितं कर्म भवति स तदनुकूले समये जन्म लभते। ग्रह नक्षत्राण्यपि तथैव यथा योगम अनुकूलः प्रतिकूला वा भूत्वा शुभम अशुभम वा फलं प्रकटयन्ति। शुभाशुभ ज्ञानानन्तरं नरः शान्त्यादि विविधोपायेन अशुभस्य परिहारं कर्तुं प्रभवेत्। एतदर्थं फलादेशः क्रियते। फलादेशः होराशास्त्रस्य विषयविशिष्टमस्ति। होराशास्त्रविभागः। ज्योतिर्विद्भिः होराशास्त्रं द्विधा विभक्तमस्ति, जातकं ताजिकं च। एतयोः अतिशयेन जातकस्यैव प्राधान्यात् होराशास्त्रं जातकशास्त्रनाम्ना प्रथितम्। जातकशास्त्रे जन्मकाल ग्रह नक्षत्र तिथि राश्यादीनाम् आधारेण फलादेशः क्रियते। बृहज्जातकादयो ग्रन्थाः जातकशास्त्र सम्बद्धाः सन्ति। ताजिकशास्त्रे च गोचराधारेण फलादेशः। ताजिक नीलकंठी प्रभृतयो ग्रन्थाः अस्मिन् प्रभागे गण्यन्ते। केषाञ्चन होराशास्त्र सम्बद्धानां ग्रन्थानां परिचयः क्रियमाणो अस्ति। तत्र सर्वप्रथमं बृहत्पराशर होराशास्त्रम्। पराशर मुनिना विरचितः बृहत्पराशर होराशास्त्रम् इति ग्रन्थः जातकशास्त्रस्य प्रसिद्ध होराग्रन्थो अस्ति। अयं ग्रन्थः पराशर मैत्रेय संवादेन संग्रथितः केनचित् दैवज्ञेन संगृहीतो अस्ति। अस्मिन् ग्रन्थे जातक सम्बद्धाः विषयाः विशिष्टतया विशदरूपेण च विवर्णिताः सन्ति। अस्मिन् ग्रन्थे 98 संख्याकाः अध्यायाः, मतान्तरेण 100 संख्याकाः अध्यायाः सन्ति। पराशर होराशास्त्रस्य लघुरूपं मध्यमरूपं च प्रकाशितं दृश्यते। लघुरूपं हि लघुपाराशरी नाम्ना ज्योतिर्विदां मध्ये प्रथितमस्ति। मध्यमरूपेण प्रथितः मध्यपाराशरी ग्रन्थः, बृहद्रूपेण बृहत्पराशर ग्रन्थः पूर्वोत्तरेति खण्डद्वये विभक्तो अस्ति। बृहज्जातकम्। ब्राह्ममिहिर विरचिते अस्मिन् ग्रन्थे 27 अध्यायाः सन्ति। ग्रन्थेऽस्मिन् आचार्येण जातकसम्बद्धाः विषयाः विस्तरेण स्पष्टतया च विवरणिताः सन्ति। लघुजातकम्। आचार्य ब्राह्ममिहिरेणैव बृहज्जातक ग्रन्थस्य सारसंक्षेपरूपा लघुजातकम् इति ग्रन्थः विरचितो अस्ति। तत्रैव आचार्येण उक्तम् अस्ति, होराशास्त्रं वृत्तैर्मया निबद्धं निरीक्ष्य शास्त्राणि यत्तस्याप्यार्याभिः सारम् अहं सम्प्रवक्ष्यामि। अस्य ग्रन्थस्य प्रयोजनं विवर्णयन् स कथयति यत् यदुपचित मन्य जन्मनि शुभाशुभं तस्य कर्मणा पक्तिं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव। अस्मिन् ग्रन्थे वर्णिताः विषयाः सन्ति राशिप्रभेदः, ग्रहभेदः, ग्रहमैत्री विवेचनं, ग्रहस्वरूपं, गर्भाधानादि सूतिका प्रकरणम्, अरिष्टविचारः, दशान्तरदशा चेति। ताजिक शास्त्रे वर्ष प्रवेशकालीनं लग्नम् आश्रित्य फलादेशः क्रियते। यदा वा जातकस्य आयुषः किमपि सौरवर्षं समाप्तिम् उपयाति, द्वितीयं च सौरवर्षं प्रारभते, तत्कालिकं लग्नम् आधारीकृत्य यः फलादेशः क्रियते तत् ताजिकशास्त्रसम्बद्धो भवति। केषाञ्चन ग्रन्थानाम् एतद्विषयकानां परिचयः अधः प्रदीयमानमस्ति। सर्वप्रथमं तत्र ताजिक नीलकण्ठी ग्रन्थोऽयं नीलकण्ठविरचितः। ग्रन्थेऽस्मिन् संज्ञा वर्ष प्रश्न प्रभेदेन त्रीणि तन्त्राणि सन्ति। ताजिक शास्त्रे ताजिक नीलकण्ठी प्रामाणिको ग्रन्थो अस्ति। ग्रन्थस्योपरि नीलकण्ठपुत्रस्य सरलाख्या नाम्नी टीका समुपलभ्यते। अस्मिन् प्रक्रमे समरसिंह प्रणीतः ताजिक तन्त्रसारः, नारायणेन विरचितः ताजिक भूषण निधि, बालकृष्णेन विरचितः ताजिक कौस्तुभश्चेति विशिष्टाः ताजिक ग्रन्थाः सन्ति। विशिष्ट ज्योतिर्विदां परिचयः अप्यत्र प्रदीयते। अत्र ज्योतिषशास्त्रस्य विशिष्टाचार्याणां परिचयः, येषां महद् योगदानेन शास्त्रमेतत् प्रथितं। ज्योतिषस्य निश्चितं स्वरूपमपि एतेषां महत्प्रयासेन प्रक्टिभूतम्। अस्मिन् प्रक्रमे लब्धमुनेः आरभ्य सुधाकरपर्यन्तं नैके विशिष्टाः ज्योतिर्विद्वांसो अभवन्, येषां मूलग्रन्थप्रणयनेन विशिष्टव्याख्याग्रन्थप्रणयनेन च ज्योतिषशास्त्रं विकासपथम् आगच्छत्। प्रथमं तावत् लब्धाचार्याः।
लब्धाचार्यः वेदाङ्गज्योतिषस्य प्रवक्तृरूपेण स्मर्यते। लब्धाचार्यस्य मूलग्रन्थस्तु नैव उपलभ्यते अधुना, किन्तु वेदाङ्गज्योतिषमिति कश्चन ग्रन्थः तत्प्रोक्तमिति ज्ञायते। ऋग्वेदज्योतिषमिति ग्रन्थविशिष्टस्तेनैव प्रणीताः। अस्मिन् ग्रन्थे 36 कारिकाः प्राप्यन्ते। ग्रन्थस्यास्योपरि सोमाकरेण केनचित् विदुषा विस्तृता लघ्वी च 2 व्याख्ये कृते स्तः। आर्यभट्टः ज्योतिषस्य आचार्येषु विशिष्टतया परिगण्यते। तस्य आर्यभट्टीयमिति ग्रन्थः सिद्धान्तज्योतिषस्य आधारत्वेन परिगृह्यते। आर्यभट्टीयमिति ग्रन्थे 10 गीतिका गणितकाल क्रिया गोलेति नाम्ना 4 पादाः सन्ति। आर्यभट्टस्य स्थानविषये ज्योतिषज्ञाः नैकमत्यं भजन्ते। केचित् विद्वांसः इमं कुसुमपुरनिवासिनं मन्यन्ते, केचित् अस्मकदेशनिवासिनम् इति। महासिद्धान्तकारः प्रथमभास्करः एनम् अस्मकदेशिनम् इति स्वीकरोति, किन्तु शङ्करबालकृष्ण दीक्षितस्तु तं कुसुमपुरदेशीयमेव अभिमन्यते। नैके अन्येऽपि विद्वांसः एवं स्वीकुर्वन्ति यत् आर्यभट्टः कुसुमपुर प्रदेशीयो, यतो हि आर्यभट्टीय ग्रन्थस्य दाक्षिणात्येषु आधिक्येन प्रचारो अस्ति। आर्यभट्टीय ग्रन्थे सूर्योदयात् दिनम् आरभते इत्युक्तमस्ति। ब्रह्मगुप्तादिभिः ग्रन्थेऽस्मिन् आचार्यैः नैके दोषाः उपस्थापिताः, तथापि अस्मिन् ग्रन्थे मौलिक सिद्धान्त प्रतिपादनत्वात् ग्रन्थस्यास्य महत्त्वं सर्वैरपि विद्वद्भिः मुक्तकण्ठेन स्वीकृतम्। वराहमिहिरः ज्योतिषशास्त्रस्य प्रथमाचार्योऽस्ति। अनेन ज्योतिषशास्त्रं सिद्धान्तसंहिता होरेति स्कन्धत्रये विभागं कृत्वा विशिष्टतया व्याख्यातम्। स स्व अप्रतिमबुद्धिवैभवेन शास्त्रेऽस्मिन् नैकाः विशेषताः समावेशितवान्। एतस्य जन्म 5+500 ख्रीष्टाब्दे अभवत्। बृहज्जातकग्रन्थे अनेन स्वविषये समुक्तमस्ति। आदित्यदासतनयस्तदवाप्तबोधः काम्पिल्लकेशवित्रिलब्धप्रसादाः आवन्तिको मुनिमतान्यवलोक्य सम्यक् घोरां वराहमिहिरो रुचिरां चकार। वराहमिहिरकृतानां जातकग्रन्थानां विषयः सर्वसामान्यो गम्भीरः मतान्तरपरिपूर्णश्चास्ति। ज्योतिषशास्त्रस्य 3 स्कन्धेषु एतेन ग्रन्थाः विलिखिताः। सिद्धान्तपक्षे 5 सिद्धान्तिका, जातकारणवश्चेति, संहितापक्षे बृहत्संहिता समाससंहिता चेति, होरापक्षे बृहज्जातकं लघुजातकं चेत्यादयस्तस्य प्रसिद्धाः ग्रन्थाः सन्ति। अस्य ज्योतिषस्य 3 स्कन्धेषु लेखनी सममेव साफल्यतया धावति। तदतिरिच्य रचनायाः काव्यात्मकत्वम् अतीव प्रशंसास्पदमस्ति। रचनायामेतस्य सारल्यं, संक्षिप्तीकरणं, स्पष्टत्वं, गूढार्थत्वं च विशिष्टरूपेण विद्यन्ते। अस्य विषयान्तरेष्वपि पाण्डित्यं प्रगाढरूपेण दृश्यते। कल्याणवर्मणः कालः 8सप्तत्यधिक 500तमः ईस्वीयो मन्यते। एतेन यावनहोराशास्त्रसारं संकलितं कृत्वा सारावलीति जातकग्रन्थो विरचितः। सारावलीग्रन्थः ब्राह्ममिहिरकृत बृहज्जातकग्रन्थादपि दीर्घो अस्ति। जातकशास्त्रदृष्ट्या अयं ग्रन्थः महत्त्वपूर्णो अस्ति। ब्रह्मगुप्तः अयं वेदविद्यायाः निपुणः प्रतिष्ठितः विशिष्टश्च विद्वान् आसीत्। अस्य जन्म पंजाब प्रान्तान्तर्गते भिल्लनालका नामके स्थाने 890+500तमे ईस्वीये शतके बभूव। एतेन ब्रह्मस्फुट सिद्धान्त नामको ग्रन्थो विरचितः। ब्रह्मगुप्तः ज्योतिषस्य प्रौढः विद्वान् आसीत्। एतेन बीजगणितस्य नैके नियमाः प्रतिपादिताः। भास्कराचार्यः वराहमिहिर ब्रह्मगुप्तयोः अनन्तरं कश्चनान्यो ज्योतिर्विद् यो जातः स भास्कराचार्य एव आसीत्। भास्कराचार्यस्य सिद्धान्तशिरोमणिः करुणकुतूहलं चेति प्रसिद्धौ ग्रन्थौ स्तः। ब्रह्मगुप्तस्य ब्रह्मस्फुट सिद्धान्तं पृथुदकस्वामिनो भाष्यं च गृहीत्वा
एतेन सिद्धांत शिरोमणिरिति ग्रंथो विरचितः। आर्यभट्ट लल्ल ब्रह्मगुप्ताद्याचार्याणां मतस्य समालोचनम् अपि एतेन कृतम्। एतेन सिद्धांत शिरोमणि ग्रंथस्य उपरि वासनाभाष्यमपि विलिखितम् अस्ति। आचार्येण अनेन गणित ज्योतिषस्य समुचितः विस्तारः कृतः। वैद्यनाथः वैद्यनाथस्य स्थितिकालः 50+1300 शकाब्दम् अनुमन्यते। अस्य जातक पारिजात नामकः प्रसिद्धो जातक ग्रंथो अस्ति। ग्रंथस्यास्य आदौ आत्मपरिचयं कारयन् कथयति। भारद्वाज कुलोद्भवस्य विदुषः श्रीवेङ्कटाद्रेरिह ज्योतिषशास्त्र विशारदस्य तनयः श्रीवैद्यनाथाः सुधीः। होरासार सुधारसज्ञ विबुध श्रेणी मनः प्रीतये राशि स्थान निरूपणादि सकलं वक्षे यथानुक्रमम्। अनेन संज्ञायते यदयम् आचार्यः भरद्वाज गोत्रीयः श्री वेङ्कटसुतो अस्ति। अनेन विरचितः जातक पारिजात इति ग्रन्थः अन्वर्थक नामास्ति, यतो हि ग्रन्थे अस्मिन् सर्वेऽपि जातक विषयाः साङ्गोपाङ्गरूपेण निरूपिताः इति। कमलाकर भट्टाः गोलगणितेति द्वयोः विषययोः विशिष्टो विद्वान् आसीत्। एतेन प्रचलितं सूर्यसिद्धान्तम् अधिकृत्य सिद्धान्ततत्त्वविवेक नामकः ग्रन्थो विरचितः। अयं सूर्यसिद्धान्तस्य परमपोषकः आसीत्। सिद्धांत तत्व विवेक ग्रंथे कतिपय नवीनापि विषयाः समुपस्थापिताः अनेन। कमलाकरस्य निर्णय सिंधु काव्य प्रकाश टीका चापि प्रसिद्धे स्तः सुधाकरः। महामहोपाध्यायः सुधाकर द्विवेदी 82+1600 शके काश्यां जातः आसीत्। एतस्य ज्योतिविषयकाः प्रायशः 40 ग्रन्थाः सन्ति। ज्योतिषशास्त्रम् अतिरिच्य विषयान्तरस्यापि अयम् अद्वितीयो विद्वान् आसीत्। वर्तमान ज्योतिषशास्त्रस्य अयम् उद्धारकत्वेन अभिमन्यते। दीर्घवृत्तलक्षणं, विचित्रप्रश्नः, पिण्डप्रभाकरः, धराभ्रमः, ग्रहणकरणं, गणकतरङ्गिणी चेत्यादयो विशिष्टा ग्रन्थाः सन्ति। अन्यच्च ब्रह्मस्फुट सिद्धांत, सूर्य सिद्धांत, ग्रहलाघव, महासिद्धांत, पंचसिद्धांतिका ग्रंथानां टीकाः प्रणीताः अनेन। इत्थं वेदपुरुषस्य चक्षुभूतं ज्योतिषशास्त्रं ज्योतिषां ग्रह नक्षत्राणां गतिं स्थितिं चाधिकृत्य जगति तले तेषां ग्रह नक्षत्राणां यो हि प्रभावः पतति तस्य विवेचनं विस्तृत रूपेण करोति। यतो हि व्यवहारशास्त्रमिदं व्यवहार्यस्य शास्त्रस्य उपयोगिता, व्यवहार्यस्य शास्त्रस्य महन् महत्त्वं सर्वैरेव अनुभूयते क्षणे क्षणे पदे पदे च। अस्माभिः अस्मिन् पाठ्यांशे शास्त्रस्य क्रमिक विकासः कथम् अभूत् इत्यवबोधः कृतः। अग्रिमे पाठ्यांशे वयं शास्त्रस्य वेदांगत्वेन कथं विकासः अभवत् तस्मिन् विषये अध्ययनं करिष्यामः। नमस्कारः।